नमो देव्ये महादेव्ये शिवाय सततम् नमः नमः प्रकृत्ये भद्राये नियतः प्रणतास्मताम् रुद्राये नमो नित्याये गौर्ये धात्रे नमो नमः ज्योत्स्नाये चेन्दुरूपिण्ये सुखाये सततम् नमः कल्याण्ये प्रणताम् वृद्धये सिद्धये कुर्मो नमो नमः नैरत्ये भूभृतां लक्ष्मै शर्वाण्ये ते नमो नमः दुर्गाये दुर्गपालाये साराय सर्वकारिण्ये ख्याते तथैव कृष्णाये धूम्राये सततं नमः अतिसौम्यातिरुद्राये नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाये देव्ये कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिका नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्ये विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या
भूतेषु सततं तस्य व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्सन्नेतदव्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरः पूर्वं भीष्टसंशया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः। या साम्प्रतं चोधत दैत्यतापिते तस्माभिरीशा च सुरेण नमस्तते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ शान्तिः शान्तिः शान्तिः।